यजन्त यज्ञमायजन्त यज्ञमायजन्त देवा आयजन्त यज्ञमायजन्त देवाः अयजन्त देवा आयजन्त देवास्तानि तानि देवा आयजन्त देवास्तानि तानि देवास्तानि धर्माणि तानि देवास्तानि धर्माणि तानि धर्माणि तानि धर्माणि प्रथमानि धर्माणि तानि धर्माणि प्रथमानि धर्माणि प्रथमान्या आसन् प्रथमानि धर्माणि प्रथमान्या आसन् प्रथमान्या आसन्नित्या आसन् तेह हते हनाकं हते हनाकं नाकं हनाकं महिमानो नाकं हनाकं महिमाना नाकं महिमानो नाकं महिमानस्सजन्ते महिमानो नाकं महिमानस्सजन्ते महिमानो महिमानस्सजन्ते यत्र सजन्ते महिमानो नस्सजन्त यत्र सजन्ते यत्र पूर्वे यत्र सजन्ते यत्र पूर्वे